रुद्रम अणुवाक 8 नम सोमाय च रुद्राय च नम ताम्राय चारुणाय च नम संगाय च पशुपतये च नम उग्राय च भीमाय च नम अग्रेवदाय च दूरेवदाय च नम हंद्रे च अनीयसे च नम विक्षेप्यो ऋकेशेप्यो नमस्ताराय नम संभवे च मयोभवे च नम संग्राय च मयस्कराय च नम शिवाय च शिवतराय च नम स्थित्याय च कूल्याय च नम पार्याय च वार्याय च नम प्रतरणाय चोतरणाय च नम आचार्याय चालाद्याय च नम सस्प्याय च फेण्याय च नम सीकत्याय च पिर्वाह्याय च।